श्री गुरुभ्यो नमः। भूषणसारः स्फोटनिरूपणम्। अन्यथा इत्युक्ते प्रकृतिप्रत्यययोः समभिव्याहाररूप आकाङ्क्षा एव। तत्र वाक्ये पृथक् शक्ति नास्ति इति उक्तम्। तर्हि कथं वा सम्बन्धरूप अर्थस्य बोधः कुत्र कुत्र इत्युक्ते पचति इत्यत्र पच धातोः पाकः अर्थः, प्रत्ययस्य कृतिः अर्थः। अस्माकं तावत् कीदृश अर्थः अपेक्षते? जनकत्वसम्बन्धावच्छिन्न पाकत्वावच्छिन्न प्रकारता निरूपित कृतित्वावच्छिन्न विशेष्यताशाली कृतित्वावच्छिन्न विशेष्यताशाली विशेष्यताशाली बोधः इति उच्यते। न विशेष्यता विशेष्यताशाली बोधः इत्युच्यते। विशेष्यताशाली बोधः इत्युक्ते विशेष्यताशाली शाली यत् विशेष्यं तद्विषयकः बोधः इति भवति। अयं बोधः कथं भवति इति पृष्टे अत्र कारणं किम् इति पृष्टे समभिव्याहाररूप आकाङ्क्षा एव इति उक्तम्। एवञ्च आकाङ्क्षया एव वयं तावत् तत्र किं वदामः? वयं अन्यत्र अस्माकं ग्रन्थेषु अन्यशब्दः कश्चन प्रयुज्यते किल, तत्र संसर्गमर्यादा इति वयं वदामः। अत्र समभिव्याहाररूप आकाङ्क्षा इति प्रयुज्यते। अन्यथा एवं यदि नाङ्गीक्रियते इत्युक्ते तत्र किम् उक्तं? तत्र घटपदाव्यवहितोत्तरत्वविशिष्ट अम्पदत्वरूप आकाङ्क्षा एव इति उक्तम्। इत्युक्ते एवं परस्परं सम्बन्धः यदि आकाङ्क्षया भासेत तर्हि प्रकृतिः पूर्वत्र स्यात्, परत्र प्रत्ययः स्यात्। एवञ्च प्रकृतिप्रत्ययाभ्यामेव एतादृश अर्थस्य आकाङ्क्षया बोधः भवति। यत्र तावत् प्रकृतिः नास्ति, प्रत्ययः नास्ति, तत्र एतादृशबोधः न स्यात्। अन्यथा इत्युक्ते घटपद प्रकृत्यव्यवहितोत्तरत्वविशिष्ट प्रत्ययपदत्वरूप आकाङ्क्षा यदि न स्वीक्रियते तर्हि किं भवति? घटः कर्मत्वं। किमर्थम् एवं प्रयुज्यते? घटम् आनय इति प्रयोगः। अत्र तावत् पचति इति पूर्वम् आरब्धम्। इदानीं तावत् घटम् इति स्वीकुरु। घट इति प्रत्ययः, प्रकृतिः अम् इति प्रत्ययः, परन्तु घटम् इति न प्रयुज्यते। तत्स्थाने घट इति प्रकृतेः प्रकृत्यर्थं निर्देष्टुं घटः इति प्रयुज्यते। अम् इति प्रत्ययः प्रत्ययस्य अर्थं तत्र कर्मत्वं निर्देष्टुं कर्मत्वम् इति शब्दः प्रयुज्यते। आनय इत्यत्र आङ्पूर्वक नी धातोः अर्थः तावत् आनयनं। तर्हि आनयनम् इति शब्दः प्रयुज्यते। ति इति प्रत्ययस्य तावत् आनय वा, तसिप् इति प्रत्ययस्य तावत् कृतिः अर्थः, कृतिः इति प्रयुज्यते। एवञ्च इतः पूर्वं किमुक्तं? यदा प्रकृतिः प्रयुज्यते तदव्यवहित उत्तरं प्रत्ययः प्रयुज्यते, तदानीमेव आकाङ्क्षा भवति। तदानीमेव किं भवति? परस्परं सम्बन्धरूपार्थस्य बोधः भवति, भानं भवति इति उक्तं। प्रकृतिप्रत्ययोः आवश्यकता नास्ति। पूर्वत्र किमपि पदं भवतु, उत्तरत्र किमपि पदं भवतु,
तदापि आकांक्षा भवति एव किल इति न प्रष्टव्यं। तथा सति इत्युक्ते प्रकृतिः नास्ति, प्रत्ययः अपि नास्ति, तत्स्थाने प्रकृत्यर्थबोधकम् अन्यत् पदं प्रयुज्यते, प्रत्ययार्थबोधकम् अन्यत् पदं प्रयुज्यते इत्युक्ते तदानीमपि किं स्यात्, प्रकृतिप्रत्ययोः प्रयोगे यः बोधः स्यात् सः बोधः अत्रापि इत्युक्ते प्रकृतिप्रत्ययोः प्रयोगः नास्ति, अपि तु प्रकृत्यर्थबोधकं पदं प्रत्ययार्थबोधकं पदं यत्र प्रयुज्यते तत्रापि स एव बोधः स्यात्। कुत्र? घटः कर्मत्वम् आनयनं कृतिः इत्यत्र। कथं घटमानय इति प्रयोगे कीदृशः बोधः भवेत्? आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारता निरूपित कर्मत्वावच्छिन्न विशेष्यताकः। अवगतं वा? तत्र घटः कर्मत्वम् इत्युक्ते कर्मत्वस्य आधेयः कः? घटः। तर्हि घटपदार्थस्य घटः इति पदस्य अर्थस्य कर्मत्वम् इति पदस्य च यः अर्थः तस्य च मध्ये कः सम्बन्धः? आधेयत्वसम्बन्धः। एवञ्च आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न सम्बन्धावच्छिन्नः किञ्च घटत्वावच्छिन्नः यः घटः तत्प्रकारता निरूपित घटनिष्ठप्रकारता निरूपित कर्मत्वावच्छिन्न इत्युक्ते अस्माकं कीदृशः बोधः? घटनिरूपित आधेयत्वावच्छिन्नं कर्मत्वम् इत्येवं किल? घटनिरूपित आधेयतावच्छिन्नं कर्मत्वं तदेव किमित्युक्तम्? आधेयत्वसम्बन्धावच्छिन्न घटत्वावच्छिन्न प्रकारता घटत्वावच्छिन्नः घटः तन्निष्ठा प्रकारता तादृशप्रकारता निरूपित कर्मत्वावच्छिन्न विशेष्यता कः? कर्मत्वत्वावच्छिन्नं किम् इत्युक्ते कर्मत्वं। कर्मत्वमेव किं भवति? विशेष्यं भवति इत्युक्ते किं? घटनिष्ठकर्मत्वम् इति यत् तदेव एवम् उच्यते। विशेष्यताकः बोधः स्यात्। कुत्र? घटः कर्मत्वम् इत्युक्ते एव एवं बोधः स्यात्। तदनन्तरं निरूपकत्वसम्बन्धावच्छिन्न कर्मत्वावच्छिन्न प्रकारता निरूपित आनयनत्वावच्छिन्न विशेष्यताकः। कर्मत्वम् आनयनम् इति विद्यते किल? तत्र कर्मत्वम् इति पदस्य यः अर्थः तस्य आनयनम् इति यत् पदं तस्य यः अर्थः तस्य च मध्ये कः सम्बन्धः इत्युक्ते पश्यतु। घटम् आनय इति वक्तव्ये घटः कर्मत्वम् आनयनम् इति विद्यते किल? तर्हि आनयने कर्मत्वस्य अन्वयः कथम् अन्वयः इत्युक्ते निरूपकत्वसम्बन्धावच्छिन्न कर्मत्वावच्छिन्न इत्युक्ते कः कयोर्मध्ये? कर्मत्वस्य आनयनस्य च मध्ये निरूपकभावः। एवञ्च कर्मत्वनिरूपितं किं भवति? आनयनम्। एवञ्च तदेव किल? तर्हि निरूपकत्वम् इति यः सम्बन्धः तादृशसम्बन्धावच्छिन्नं किं भवति? कर्मत्वं भवति। कर्मत्वं भवति। तत्र किं विद्यते? कर्मत्वत्वं विद्यते। एवञ्च तत् कर्मत्वं कर्मत्वत्वावच्छिन्नं विद्यते।
तादृशकर्मत्वत्वावच्छिन्न प्रकारता निरूपितं किम् आनयनत्वावच्छिन्न विशेष्यताकः आनयनत्वावच्छिन्नं किम् आनयनत्वावच्छिन्नं किम् आनयनक्रिया तादृश आनयनक्रिया विशेष्यताकः एवञ्च बोधे आनयनं विशेष्यं विद्यते कर्मत्वं तावत् प्रकारः विद्यते इत्येवं मनसि तदेव कर्मत्वम् इदानीं प्रकारविधया भासते क्रियायां कुत्र आनयने आनयनत्वावच्छिन्न विशेष्यताकः बोधः स्यात् तदनन्तरम् अनुकूलत्वसम्बन्धावच्छिन्न आनयनत्वावच्छिन्न प्रकारता निरूपित कृतित्वावच्छिन्न विशेषता निरूपकः बोधः पुनश्च कथम् आनयनं कृतिः इति उक्तं तर्हि आनयनपदार्थस्य कृतिः इति पदार्थे अन्वयक्रमः कथम् इत्युक्ते अनुकूलत्वसम्बन्धावच्छिन्न इत्युक्ते आनयनानुकूला कृतिः इति वदामः तर्हि कृतिः कथं कृतौ कः सम्बन्धः विद्यते अनुकूलत्वसम्बन्धः विद्यते कृतिः तावत् न आनयनं विद्यते किल आनयनं कृतौ तावत् अनुकूलत्वसम्बन्धेन अस्ति आनयनस्य कृतौ अनुकूलत्वं सम्बन्धः कृत्या साकम् अनुकूलत्वरूपसम्बन्धः अस्ति एवञ्च आनयनं कथं विद्यते अनुकूलत्वसम्बन्धावच्छिन्नं विद्यते आनयनम् अनुकूलत्वसम्बन्धावच्छिन्न आनयनत्वावच्छिन्न आनयनं पुनः आनयनत्वावच्छिन्नं विद्यते एवञ्च इदानीं कथम् अस्माकं बोधः आनयनानुकूला कृतिः इति तादृशबोधे विशेष्यं भवति कृतिः प्रकारः भवति आनयनम् अतः आनयने किं विद्यते प्रकारता विद्यते आनयननिष्ठप्रकारता निरूपिता आनयननिष्ठप्रकारता निरूपिता का विशेष्यता सा च विशेषिता कुत्र भवति कृतौ स्यात् प्रकारता निरूपिता का विशेष्यता सा च पुनः कथं विद्यते कृतित्वावच्छिन्ना कृतित्वावच्छिन्ना न भवति कृतित्वावच्छिन्ना या कृतिः तन्निष्ठा भवति विशेष्यता यतः कृतिः एव विशेष्यभूता अतः तन्निष्ठा भवति शब्दங்கள்லாம் போட மாட்டார் போட்ட நாமளா தான் இதை வந்து அனுமானம் பண்ணிக்கணும் சரியா कृतित्वावच्छिन्न विशेष्यता निरूपकः बोधः निरूपकः इति किमर्थम् उक्तवान् तादृशविशेष्यताकः इति भवतु किल विशेष्यता निरूपकः बोधः निरूपकशब्दः किमर्थमिति एकवारं चिन्तयतु सर्वत्र एवमेव किल विशेष्यताकः अत्रापि विशेष्यताकः एव किल स्यात् अत्र विशेष्यता किन्निष्ठा कृतिनिष्ठा तादृश एव भवतु इदानीं किं भवति घटः कर्मत्वम् आनयनं कृतिः इति उपयुज्यते येभ्यः शब्देभ्यः अस्माकं बोधः भवति तस्य बोधस्य स्वरूपमेव इदानीम् अनुद्यते तर्हि कथं भवति विशेष्यताकः किम् अन्ते किं विद्यते कृतिः एवञ्च तादृशविशेष्यता निरूपकः बोधः निरूपकशब्दः किमर्थं प्रयुज्यते वदतु विशेष्यता निरूपिता विशेषिता बोधे वर्तते तन्नड विशेषता निरूपकः बोधः इत्येव किल अस्ति पदम् एवं विशेषता निरूपकः बोधः कथं भवति विशेष्यता अत्र बोधे तावत् विशेष्यविधया भासते तर्हि बोधे अत्र विशेष्यता भवति विशेषिता भवति विशेष्यता निरूपकः इत्युक्ते विशेष्यतायां किं कृतिनिष्ठविशेष्यतायां बोधः निरूपकः इत्यर्थः कृतिनिष्ठविशेषतायां बोधः निरूपकः भवति वा तदेव किल विशेष्यता निरूपको बोधः स्यात् इति किल स्यात् तत् चिन्तयामः एवं साधु स्यात् विशेष्यताकः बोधः इत्युक्ते साधु तर्हि एवं स्यात् एवं भवति वा न भवति
एवं च किम् अस्माभिः चिन्तनीयं केवलम् आकाङ्क्षावशात् एवं बोधः न अपि तु प्रकृतिप्रत्यययोः पौर्वापर्यविशिष्टत्वेन समभिव्याहारः स्यात् तदानीमेव आकाङ्क्षा भवति। एवञ्च वाक्यशक्तिः शक्तिः पृथक् शक्तिः नाङ्गीकर्तव्या। यादृशसमभिव्याहारप्रयुक्तं यत्प्रकारक यत्संसर्गक यद्विशेष्यकबोधः अनुभवसिद्धः तादृशपदसमभिव्याहाररूपाकाङ्क्षा तादृशशाब्दबोधप्रयोजिका। किञ्च पश्यतु तत्र यादृशबोधं प्रति यादृशसमभिव्याहारः लोके प्रसिद्धः विद्यते तादृशसमभिव्याहारे सत्येव तादृशबोधः भवति। च लोके सर्वं सिद्धं विद्यते इत्युक्ते इदानीं कश्चन वदति इदानीं तावत् प्रकृतिप्रत्ययोः समभिव्याहारः प्रत्ययः प्रथमं प्रयुज्यते प्रकृतिः अनन्तरं प्रयुज्यते तर्हि बोधः भवति वा इत्युक्ते तथा न एवञ्च पूर्वं प्रकृतिः स्यात् परत्र कुत्रचित् बहुच्चिति एकः प्रत्ययः सः पूर्वत्र प्रयुज्यते बहुच्चिति प्रत्ययः सः पूर्वत्र प्रयुज्यते एवञ्च सर्वत्र न प्रायः प्रकृतिः पूर्वत्र प्रत्ययः परत्र एवञ्च यादृशबोधः तव अपेक्ष्यते तादृशबोधजनकत्वेन यादृशसमभिव्याहारः लोके प्रसिद्धः तादृशशब्दप्रयोगे सत्येव तादृशबोधः भवति। अस्माभिः तद्धर्मावच्छिन्नविशेषकशाब्दत्वावच्छिन्नमिति तदेव यादृशसमभिव्याहारप्रयुक्तम् अवगतं वा यत्प्रकारक यत्संसर्ग यद्विशेष्यकबोधः प्रयुक्तम् इति मास्तु प्रयुक्तः इति अस्तु। यादृशसमभिव्याहारप्रयुक्तः इत्युक्ते प्रकृतिः प्रथमं प्रयोक्तव्यः प्रत्ययः परत्र प्रयोक्तव्यः इति यादृशसमभिव्याहारः लोके विद्यते तत्प्रयुक्तः तादृशसमभिव्याहारे सति यत्प्रकारक यः प्रकारतया भवेत् यः संसर्गः यच्च विशेष्यं स्यात् तादृश अनुभवः यदि लोके प्रसिद्धः तर्हि पदसमभिव्याहाररूपा आकाङ्क्षा तादृशशाब्दबोधप्रयोजिका कारणं भवति। एवञ्च लोके यद्यत् यथा यथा प्रसिद्धं तथा एव किं ज्ञानं भवति बोधः भवति। अस्ति च घटमानय इत्यत्र घटनिष्ठकर्मतानिरूपक आनयनजनिका कृतिरिति बोधप्रयोजिका आकाङ्क्षा। घटः कर्मत्वम् आनयनं कृति इत्यत्र तु सा नास्ति अतः न तादृशः बोधः अनेन। अयं वदति किमर्थं घटम् आनय इत्युक्ते बोधः भवति इति वदसि। घटः कर्मत्वम् आनयनं कृतिः इत्युक्ते बोधः न भवति इति वदसि तत् कथम् इति पृच्छति इत्युक्ते पश्यतु घटम् इति विद्यते तत्र घट इति प्रकृतिः अम् इति प्रत्ययः आनय इति विद्यते तत्र आङ् उपसर्गपूर्वक नी धातुः परत्र तावत् सि प्रत्ययः विद्यते। इदानीं घट इत्यस्य कः अर्थः घटः प्रकृतेः अर्थः एव घटः इति मया उच्यते। अम् इत्यस्य अर्थः एव कर्मत्वम् इति उच्यते। आनि इत्यस्य अर्थः एव आनयनम् इति उच्यते। सिप् इत्यस्य अर्थः एव कृतिः सर्वं साधु एव किल सर्वं साधु परन्तु तत्र बोधः भवति अत्र बोधः न भवति इति किमर्थम् इति पृच्छति। तदर्थं वदति तादृश इत्युक्ते घट अम् आन य इति एवं प्रयुक्ते एव सः बोधः इत्युक्ते किं घटकर्मक आनयनानुकूला कृतिः इति तादृशशब्दप्रयोगे सत्येव तादृशबोधः लोके अनुभवसिद्धः। एवञ्च तादृशबोधः यदि अपेक्ष्यते तर्हि तादृशः एव प्रयोगः अपेक्ष्यते। अत्र यद्यपि तत् तुल्यं विद्यते एतत् तथापि एतादृशसमभिव्याहारे सति तादृशबोधः लोके अनुभवसिद्धः नास्ति इति कारणात् एवं वदामः।
तद् उक्तं घटः कर्मत्वम् आनयनं कृति इत्यत्र तु सा नास्ति, अतः न तादृशः बोधः अनेन। सैव शाब्दबोधप्रयोजिकाकाङ्क्षा व्याकरणेन प्रकृतिप्रत्ययादिबोधनद्वारा प्रतिपाद्यते। इदानीम् इयम् आकाङ्क्षा विद्यते किल इत्युक्ते तत्रापि घट अम् इति विद्यते, अत्रापि घटः कर्मत्वम् इति विद्यते, तथापि किमर्थं तत्र आकाङ्क्षा भवति अत्र आकाङ्क्षा न भवति? का आकाङ्क्षा? तत्र पश्यतु घट अम् इति विद्यते, अस्माभिः किं प्रयुज्यते तत्र घटनिष्ठकर्मत्वं, किं घटनिष्ठकर्मत्वम् अथवा घटनिष्ठ आधेयता निरूपित अधिकरणताश्रयः कर्मत्वम् इत्येवं घटम् इत्यस्य अर्थविवरणं क्रियते। सा आकाङ्क्षा तत्र भवति, सा आकाङ्क्षा अत्र न भवति इत्युक्ते व्याकरणं किं करोति? घटम् इति शब्दः लोके विद्यते किल, तत्र एव घट इति प्रकृतिः, अम् इति प्रत्ययः इति व्याकरणं बोधयति। एवं बोधनद्वारा व्याकरणं किं बोधयति इत्युक्ते तयोः प्रयोगे एव तत्र आकाङ्क्षा भवति इति व्याकरणं बोधयति इति वदति। अवगतं वा? सैव शाब्दबोधप्रयोजिका आकाङ्क्षा व्याकरणेन प्रकृतिप्रत्ययादिबोधनद्वारा प्रतिपाद्यते। सा च आकाङ्क्षा ज्ञाता सती शाब्दबोधप्रयोजिका, दाहं प्रति वह्निरिव न स्वरूपसती प्रयोजिका। इदानीं पश्यतु, लोके कानिचन कारणानि सन्ति, कानिचन कारणानि यदि कारणं विद्यते तर्हि कार्यम् अवश्यं स्यात्। बहुत्र कारणानि तादृशानि एव सन्ति। कुत्र वह्निः यदि अस्ति तर्हि दाहः अवश्यं भवति। वह्निः तत्र अस्ति इति अयं जानाति, ज्ञात्वा हस्तं निक्षिपति, तदानीमपि दाहः भवति। वह्निः तत्र विद्यते इति अयं न जानाति, अथवा वह्नौ दाहः विद्यते इति अयं न जानाति। उभयथापि यदि हस्तेन स्पृष्टे सति अवश्यं दाहः भवति। एवञ्च लोके कानिचन कारणानि कथं सन्ति इत्युक्ते तत्र स्वरूपतः तानि कारणानि कार्यं जनयन्ति एव। ज्ञानं भवतु वा न वा, कार्यं भवति एव, परन्तु कुत्रचित् तथा नास्ति। तथा अस्ति इति ज्ञाने जाते एव, यद्यपि कारणं विद्यते, कारणज्ञाने सत्येव कार्यं भवति अथवा कार्यं न भवति। एवं कुत्रचित् प्रकृतौ तावत् इदानीं घटम् इति शब्दः प्रयुज्यते। कश्चन तावत् व्याकरणं जानाति, कश्चन व्याकरणं न जानाति। एवञ्च यः व्याकरणं जानाति तस्य इदानीं पश्यतु, उभयत्र यः व्याकरणं जानाति तं प्रति घटम् आनय इति पदम् इति वाक्यं प्रयुज्यते। यः व्याकरणं न जानाति तं प्रत्यपि घटम् आनय इति प्रयुज्यते। उभावपि शृणुतः, उभयत्र घट इति प्रकृतिः उभयत्र विद्यते, अम् इति प्रत्ययः उभयत्र विद्यते। तथापि त्वया किम् उक्तं, यदि कारणं विद्यते तर्हि कार्यं स्यात् किल, तर्हि उभयत्र प्रकृतिः इति कारणं विद्यते, प्रत्ययः इति कारणं विद्यते उभयत्र। तर्हि अवश्यम् उभयत्र इत्युक्ते यः व्याकरणं जानाति तस्यापि, यः व्याकरणं न जानाति तस्यापि कथं बोधः स्यात् इत्युक्ते घटनिष्ठ आधेयता निरूपित अधिकरणताश्रयः कर्मत्वम् इति किल बोधः स्यात्। कारणमस्ति तर्हि कार्यं किं? ज्ञानमेव, आकाङ्क्षा एव किल कार्यं। तर्हि आकाङ्क्षया एतादृशबोधः स्यात् किल, भवति वा? अथवा अन्यदपि पश्यतु, संस्कृतमेव न जानाति,
घटम् इति घटं संस्कृतं न जानाति, घटम् इति प्रयुक्तवान् कश्चन शब्दं, तर्हि घटम् इति शृणोति यः संस्कृतं न जानाति सोऽपि शृणोति, यः संस्कृतं जानाति सोऽपि शृणोति। उभयत्र कार्यं विद्यते, यदि उभयत्र कारणं विद्यते, यदि कारणं विद्यते तर्हि कार्यज्ञानं स्यात् किल। भवति वा इत्युक्ते न, मया पूर्वम् उक्तं किल, कुत्रचित् ज्ञाने तत्र कारणत्वेन ज्ञाने सत्येव कार्यं भवति तद्वदति। कार्यम् आकांक्षा वा? आकांक्षा एव बोध प्रयोजिका भवति आकांक्षा इति पूर्वं सत्यं। तर्हि कारणी प्रयोजकः इत्युक्ते कारणम् इति वा? प्रकृतिप्रत्ययोः समभिव्याहारः, प्रकृतिप्रत्ययोः समभिव्याहारः कारणं, तेन किं भवति आकांक्षा भवति। आकांक्षया किं भवति, तत्र शाब्दबोधः भवति। तदर्थं प्रति आकांक्षा कारणत्वं, परन्तु प्रकृतिप्रत्ययसमभिव्याहारः कार्यत्वमेव आकांक्षा। सत्यं तद्वदति। सा च आकांक्षा ज्ञाता सती शाब्दबोधप्रयोजिका। इदानीं प्रकृतिप्रत्ययो त्यज, इदानीं सा च आकांक्षा इति आकांक्षाम् उक्तवान्। एवञ्च आकांक्षां यदि जानाति तदानीमेव शब्दबोधः भवति। मया तावत् प्रकृतिप्रत्ययपर्यन्तं गतं मया। प्रकृतिप्रत्ययाभ्यां या आकांक्षा उदेति तया आकांक्षया शब्दबोधः इति। एवञ्च आकांक्षा स्वरूपसती शब्दबोधप्रयोजिका न, अपि तु ज्ञाता सती। दाहं प्रति वह्निरिव न स्वरूपसती प्रयोजिका। वह्निः तथा नास्ति, जानाति वा नैव जानाति वा, उभयत्र दाहः भवति। घटः कर्मत्वम् इति केनचित् प्रयुक्तं, तत्र यदा कर्मत्वपदे घटपदाव्यवहितोत्तर अम्पदत्वभ्रमः कस्यचित् श्रोतुर्जातः तदा तस्य ततो घटनिष्ठं कर्मत्वम् इति बोधो जायते। यस्य तु अम्पदे कर्मत्वपदभ्रमः तस्य तादृशबोधो न जायते इति अन्वयव्यतिरेकाभ्यां ज्ञातायाः एव तत्तच्छाब्दबोधकारणीभूताकाङ्क्षायाः कारणत्वं न स्वरूपसत्याः। इदानीं किं वदति, भ्रमः भवति। भवतु इदानीं पश्यतु, इदानीं किं वदति, घटः कर्मत्वम् इति कश्चन प्रयुङ्क्ते, केनचित् प्रयुक्तं। तत्र यदा कर्मत्वपदे कर्मत्वम् इति पदं विद्यते किल, तत्र घटपद अव्यवहितोत्तराम्पदत्वभ्रमः। वस्तुतः घटम् इति प्रयोक्तव्यं, परन्तु घटम् इति न प्रयुक्तं। घटः कर्मत्वम् इति प्रयुक्तवान्, परन्तु कर्मत्वम् इति शब्दः विद्यते किल, तत्र तेन तावत् कर्मत्वम् इति शब्दः एव प्रयुक्तः। अयं तावत् अम् इति पदं प्रयुक्तवान् इति अस्य भ्रमः भवति। तदानीं किं भवति, तदानीं तावत् आकाङ्क्षा भवति, शब्दबोधः भवति। अन्यत् पश्यतु, सः घटम् इति प्रयुक्तवान्, तदानीं घट अम् इति प्रयुक्तवान्, अम् इत्येव प्रयुक्तवान्। अस्य तावत् कर्मत्वम् इति भ्रमः, कर्मत्वम् इति शब्दभ्रमः, कर्मत्वम् इति शब्दं प्रयुक्तवान् इति शब्दभ्रमः भवति। तदानीं किं भवति, तदानीं तावत् आकाङ्क्षा न भवति। यत्र आकाङ्क्षा अपेक्षते तत्र न भवति, परन्तु यत्र आकाङ्क्षा एव न अपेक्षते तत्र परन्तु भ्रमवशात् भवति। इत्युक्ते यदि सति अम्पदे सति तत्र भ्रमवशाद्वा अम्पदं स्यात्। सति अम्पदे आकाङ्क्षा भवति, शाब्दबोधः भवति। इत्युक्ते पश्यतु, इदानीम् एकेन प्रकारेण वदामि, पुनः वदामि। प्रयोक्ता तावत् घटः कर्मत्वम् इत्येव प्रयुक्तवान्। तत्र कः शब्दः विद्यते, कर्मत्वम् इति शब्दः एव विद्यते, परन्तु अम् इति शब्दः तत्र नास्ति, शब्दः नास्ति। परन्तु अयं किं चिन्तितवान्, अम् इति शब्दः तत्र विद्यते इति ज्ञातवान्। तदपि ज्ञातवान् इत्युक्ते तदपि ज्ञानं भ्रमात्मकं ज्ञानं, भ्रमात्मकमपि ज्ञानमेव किल।
प्रमा वा भवतु भ्रमः वा भवतु तदुभयं ज्ञानमेव। सः किम् उक्तवान् घटः कर्मत्वम् इति। अम् इति तावत् सः न प्रयुक्तवान्, परन्तु अम् इति भ्रमः अस्य जातः। तर्हि एतद्रीत्या तत्र अम् इति पदम् अस्ति। भ्रमविषयः अम् इति पदम् अस्ति तत्र। यदि अन्ततो गत्वा भ्रमविषयत्वेन अम् पदं विद्यते तर्हि आकाङ्क्षा भवति। तत्र घटनिष्ठ आधेयता निरूपित अधिकरणादाश्रयः कर्मत्वम् इति बोधः अवश्यं भवत्येव। अन्यत् पश्यतु, सः घट अम् इति प्रयुक्तवान्। अम् इति पदं तत्र अस्ति, परन्तु न प्रयुक्तवान् इति अस्य भ्रमः भवति। कर्मत्वम् इति पदं प्रयुक्तवान् इति अस्य भ्रमः भवति। तर्हि इदानीम् अस्य भ्रमे विषयः कः विद्यते? कर्मत्वम् इत्येव विद्यते। अम् इति तावत् ज्ञानविषयः नास्ति। यदि ज्ञानविषयः नास्ति तदानीं तावत् प्रयुक्ते अपि, प्रथम उदाहरणे अप्रयुक्तः अपि ज्ञातः इति कृत्वा शाब्दबोधं प्रति कारणत्वं भवति। द्वितीय उदाहरणे प्रयुक्ते अपि न ज्ञातः इति कृत्वा शाब्दबोधः न, आकाङ्क्षा न भवति, शाब्दबोधः न भवति। किमर्थम् एतद् उदाह्रियते? एवं च विद्यमानं कारणं न, अपि तु ज्ञातमेव कारणं भवति। तत्र प्रमरूपेण तत्र प्रमात्मकतया ज्ञातं वा भवतु, भ्रमात्मकज्ञानविषयो वा भवतु, प्रमात्मकज्ञानविषयो वा भवतु, परन्तु ज्ञानविषयत्वम् इति विद्यते तर्हि तस्य इति अवगतं वा? तदर्थमेव एतद् उदाहरणम्। इदानीं घटः कर्मत्वम् इति केनचित् प्रयुक्तं। तत्र यदा कर्मत्वपदे घटपद अव्यवहितोत्तर अम्पदत्वभ्रमः, कर्मत्वपदे घटपदाव्यवहितोत्तर अम्पदत्वभ्रमः कस्यचित् श्रोतुर्जाता तदा ततः घटनिष्ठं कर्मत्वम् इति बोधः जायते। यस्य तु अम्पदे कर्मत्वभ्रमः, कर्मत्वभ्रमः इत्युक्ते पदभ्रमः, तस्य तादृशबोधो न जायते इति अन्वयव्यतिरेकाभ्याम्, एवं च अन्वयव्याप्तिः व्यतिरेकव्याप्तिश्च विद्यते। ताभ्याम् अन्वयव्यतिरेकव्याप्तिभ्यां किं निश्चीयते इति पृष्टे ज्ञातायाः एव तत्तच्छाब्दबोधकारणीभूत आकाङ्क्षायाः कारणत्वं न स्वरूपसत्याः आकाङ्क्षायाः शाब्दबोधं प्रति कारणत्वं न, अपि तु ज्ञाता है। किं पृष्टम्? अत्र पूर्वं तावत् अम्पदं न प्रयुक्तम्, अम्पदं तावत् स्तः वर्तते, परन्तु भ्रमवशात् तस्य कर्मत्वेन तस्य ग्रहणं भवति। अम्पदं न प्रयुक्तं, कर्मत्वेन इत्युक्ते कर्मत्वपदत्वेन एव। परन्तु अत्र घट कर्मत्वम् इत्यत्र अम्प्रत्ययः भवति किल, अव्यवहितत्वमेव नास्ति तत्र। कर्मत्वम् इत्यत्र अम्पदं कुत्र विद्यते? प्रथमविभक्तिरादे, द्वितीया तथा हम प्रथमा தான் யூஸ் பண்றா. இல்லைன்னா ஏன் घटा हमने घट शब्दத்தை சொல்றதுக்காக घटः சொல்றானே. घटः कर्मत्वம் நீ சொல்றது வேணா இப்படி வேணா भ्रम வரலாம். कर्मत्वम् इत्यत्र अम् इति शब्दः श्रूयते किल, ಅದು वेणा वरला, ಅದು वेणा करेक्ट। यद्यपि कर्मत्वम् इति प्रयुक्तवान् तथापि तत्र अन्ते अम् इति ध्वनिः श्रूयते इति कृत्वा अम् इति प्रत्ययः प्रयुक्तः इति यदि भ्रमः तदानीं तावत् घटनिष्ठकर्मत्वम् इत्येवं बोधः भवति। तत्रापि अव्यवहितोत्तरत्वम् अपेक्षते किल, तथा नास्ति। कर्म इति मध्ये व्यवधानं वर्तते। प्रयोगे व्यवहितत्वेन अव्यवहितत्वेन एवं च भ्रमः एव किल। वस्तुतः व्यवधानं वर्तते, परन्तु अव्यवहितत्वेन न நான் உனக்கு எதுக்கு भ्रमं சொன்னா तत्र यदि भ्रमः स्यात् तर्हि सादृश्यं किञ्चित् स्यात्। इदानीं शुक्तिं दृष्ट्वा एव रजतभ्रमः भवति, कागदं दृष्ट्वा रजतभ्रमः न भवति कस्यापि। किं कारणं? शुक्तौ एव सादृश्यं विद्यते। तद्वत् कर्मत्वम् इत्यत्र अम् इति विद्यते इति वक्तुं शक्नुमः, परन्तु अम् कर्म घट अम् इति विद्यते किल, तत्र कर्मत्वम् इति पदं प्रयुक्तम् इति भ्रमः न भवति।
पङ्क्तिः एवं विद्यते कथञ्चित् अस्माभिः அப்படி வருமான்னு உடனே பிரமம் வருமான்னு கர்மத்துவ சப்தத்தை கேட்டு அம்மு எப்படி வரும்னா ஏதோ ஒரு முளைக்கு சமாளிச்சலாம் அம்மு இருக்குது லாஸ்ட் டைம் ஆனால் அம்முன்ற சப்தத்தை கேட்டுட்டு அது வரும்ன்றது வந்து சிரமம் தான் சொல்லியிருக்கார் ஏவஞ்ச விவக்ஷிதா விஷய ஞாதா ஏவ ஆகாங்ஷா சப்தபோத பிரயோஜிகா அது மட்டும்தான் வேறு ஒன்றும் கிடையாது न च प्रथमक्षणे घटमानय इत्याकाङ्क्षा ज्ञानं जातं द्वितीयक्षणे घटकर्मकानयनम् इति शाब्दबोधोऽपि निष्पन्नः तृतीयक्षणे उक्ताकारः शाब्दबोधः पुनरपि स्यात् ततः प्राक्क्षणे आकाङ्क्षाज्ञानस्य सत्वात् इति वाच्यम् आकाङ्क्षायां तात्पर्यविषयान्वयबोध अनभिधत्वस्यापि विवक्षितत्वात् जातबोधस्थले अजनितान्वय बोधत्वरूपस्य तात्पर्यविषयान्वयबोधानुपहितत्वस्य अभावेन उक्तदोष अनवकाशात् तदनन्तरं पुनः अन्यः विषयः प्रथमक्षणे तावत् घटमानय इति आकाङ्क्षा ज्ञानं जातं द्वितीयक्षणे घटकर्मकानयनम् इति शाब्दबोधोऽपि निष्पन्नः तृतीयक्षणे उक्ताकारः शाब्दबोधः पुनरपि स्यात् ततः प्राक्क्षणे आकाङ्क्षाज्ञानस्य सत्वात् इति इदानीं वदति इदानीम् आकाङ्क्षा नाम किम् आकाङ्क्षा नाम प्रयोजकम् इति उक्तं यदि आकाङ्क्षा कारणम् इति स्वीकुर्मः आकाङ्क्षा तावत् किं कारणं भवति यदि आकाङ्क्षा भवति आकाङ्क्षावशात् तत्र शाब्दबोधः भवति इत्युक्तं शाब्दबोधस्य स्वरूपमेव किं घटनिष्ठकर्मत्वम् इति इदानीं पश्यतु घटनिष्ठकर्मत्वम् इत्यत्र घटनिष्ठकर्मत्वम् इति बोधे ज्ञाने यः विषयः तस्य विवरणमेव घटनिष्ठकर्मत्वम् इति एवञ्च अर्थविवरणमेव ज्ञानविषयीभूतस्य पदार्थस्य विवरणमेव घटनिष्ठकर्मत्वं पुरिञ्जा तत्र घट इति अर्थः अर्थांशः घटप्रातिपदिकात् प्राप्तः कर्मत्वम् इति अर्थांशः तावत् इति निष्ठ इति अयं तावत् आकाङ्क्षावशात् भवति यदि आकाङ्क्षावशात् अयमेव शाब्दबोधः घटनिष्ठकर्मत्वम् इति संक्षेपेण अहं वदामि तत्र तावत् आधेयत्वावच्छिन्न इति एवं बहु वक्तव्यम् इदानीं यदि कारणं विद्यते तर्हि कार्यं भवति किल तर्हि प्रथमक्षणे तावत् आकाङ्क्षा भवति द्वितीयक्षणे तावत् किं शाब्दबोधः भवति शाब्दबोधस्य स्वरूपं तावत् मया इदम् उक्तं घटनिष्ठकर्मत्वम् इति भवतु तृतीयक्षणः विद्यते किल तदानीमपि पुनः घटनिष्ठकर्मत्वम् इति भवतु चतुर्थक्षणः तत्रापि घटनिष्ठकर्मत्वम् एवञ्च किं कारणम् इत्युक्ते यदि कारणं विद्यते तर्हि कार्यं स्यात् इदानीं तृतीयक्षणे प्रथमक्षणे किं कारणं विद्यते इति कारणात् द्वितीयक्षणादारभ्य सर्वेषु अपि क्षणेषु तादृशक्षणानां पूर्वत्र प्रथमक्षणे कः विद्यते कारणं विद्यते यदि कारणं विद्यते तत्र कारणस्य इदं लक्षणम् इत्युक्ते यदि कारणं स्यात् तर्हि अवश्यं तत्र कार्यं स्यादेव तदेव कारणनिष्ठकारणत्वं कारणनिष्ठकारणत्वम् इत्युक्ते सदा कार्योत्पादकत्वमेव पुरिञ्जा अपदान कारणं न अर्णु तर्हि प्रथमक्षणे यदि एवं कारणं विद्यते तर्हि तृतीयक्षणेपि स एव बोधः स्यात् किमर्थं न भवति इति पृच्छति पूर्ववर्तित्वं विद्यते किल अव्यवहितत्वया न उक्तं किल एवम् अर्थः वर्णितः वा तथा नास्ति परन्तु तथा न उक्तं किल कार्यनियतपूर्ववर्तित्वम् एवञ्च यस्मिन् क्षणे कार्यम् उत्पद्यते तदपेक्षया पूर्वक्षणवर्तित्वं किं कस्य स्यात् कारणस्य स्यात् तदेव किल पश्यतु पूर्वक्षणवर्तित्वं नास्ति इति उच्यते द्वितीयक्षणे तावत् कार्योत्पत्तिः पूर्व इत्युक्ते अव्यवहितपूर्व इति अर्थः पूर्वका तथा स्वीकारेव प्रथमक्षणे घटमानय इति आकाङ्क्षाज्ञानं जातम्
आकांक्षा ज्ञानम् इति आकांक्षारूपज्ञानं जातं। तदानीं द्वितीयक्षणे किं भवति? घटकर्मकानयनम् इति शाब्दबोधोऽपि निष्पन्नः। तृतीयक्षणे उक्ताकारः शाब्दबोधः पुनरपि स्यात्। किं ततः प्राक्क्षणे आकांक्षाज्ञानस्य सत्वात्। ततः पूर्व अव्यवहितपूर्वे तु न उक्तं, ततः प्राक्क्षणे इति न च वाच्यम्। एवं न वक्तव्यं। किमर्थम्? आकांक्षायां तात्पर्यविषय अन्वयबोध अनुभूतत्वस्यापि विवक्षितत्वात्। तात्पर्यविषय अन्वयबोध अनुपहितत्वं स्यात्। उपहितत्वं विद्यते इत्युक्ते यदि किम् आकांक्षा विद्यते, आकांक्षा एव कारणम्। परन्तु कीदृश आकांक्षा कारणं भवति इति पृष्टे तात्पर्यविषयान्वयबोध अनुपहित आकांक्षा एव कारणं भवति। किं? तात्पर्यविषयान्वयबोध उपहिता या आकांक्षा विद्यते सा आकांक्षा कारणं न भवति। एवञ्च तात्पर्यविषयान्वयबोध इदानीं पश्यतु, प्रथमक्षणे तावत् आकांक्षा विद्यते। तदनन्तरं प्रथमक्षणे या आकांक्षा विद्यते सा आकांक्षा तात्पर्यविषयान्वयबोध अनुपहिता विद्यते। इत्युक्ते भवतु द्वितीयक्षणे कः बोधः जातः? किम् इत्युक्ते किमुक्तं तत्र घटकर्मकमानयनम् इति बोधः भवति। तृतीयक्षणे पुनः घटकर्मकम् आनयनम् इति किमर्थं न जातम् इति उक्तं किल? पश्यतु, तृतीयक्षणे किमर्थं सः बोधः न भवति? तृतीयक्षणे अपि किं? प्रथमक्षणे या आकांक्षा विद्यते सा एव कारणमिति भवता उक्तं। तादृश कारणरूप आकांक्षा तृतीयक्षणेपि विद्यते। विद्यते वा न वा? आकांक्षा विद्यते तदेव किल? विद्यते इति कारणात् सा आकांक्षा तृतीयक्षणे पुनः किमर्थं घटकर्मकमानयनम् इति बोधं किमर्थं न उत्पादयति इति त्वया पृष्टं। मध्ये द्वितीयक्षणे तावत् कार्योत्पत्ति सोल्लिरण्डा आकांक्षायाः उपशमनं तु भवति किल? तदनन्तरं कथम् उपशमनम् इति त्वया उक्तं वा? आकांक्षा प्रथमक्षणे तदेव। इदानीं पश्यतु, उपशमनम् एतत् सर्वं न वक्तव्यं। त्वया किम् उक्तं? यदि कारणं विद्यते तर्हि कार्यं स्यात्। तद्रीत्या कारणं विद्यते। प्रथमक्षणे कारणं तावत् जातम् इत्युक्ते आकांक्षा विद्यते। तदनन्तरं यस्मिन् क्षणे सा नववादने यदि सा आकांक्षा उत्पद्यते तर्हि प्रलयकालपर्यन्तं सा तिष्ठति एव किल? तर्हि पुनः पुनः सा एव आकांक्षा शाब्दबोधं जनयेत् किल इत्येव प्रश्नः। इदानीं सः वदति आकांक्षा सामान्यतया किं कारणं न भवति, परन्तु कीदृशविशेषणविशिष्टा तात्पर्यविषयान्वयबोध अनुपहिता एव कारणं भवति। इत्युक्ते इदानीं पश्यतु, तृतीयक्षणे किमर्थं बोधः न भवति त्वया पृष्टं किल? तृतीयक्षणे प्रथमक्षणे आकांक्षा भवति, द्वितीयक्षणे यदा घटकर्मकम् आनयनम् इति बोधः भवति तदानीं प्रथमक्षणे या आकांक्षा तस्याः स्वरूपं कथं भवति इति पृष्टे तात्पर्यविषय अन्वयबोध अनुपहितत्वं तत्र भवति। द्वितीयक्षणे बोधः जातः,
तृतीयक्षणे यद्यपि प्रथमक्षरनिष्ठा आकाङ्क्षा विद्यते तथापि सा तात्पर्यविषय अन्वयबोध उपहिता भवति इत्युक्ते विशिष्टा भवति इत्युक्ते त्वया उपशान्ता इति त्वया अन्यत् पदं प्रयुक्तम् इदानीं तावत् अन्यः प्रकारः उच्यते इदानीम् इयम् आकाङ्क्षा विद्यते किल सा द्वितीयक्षणे यः बोधः विद्यते स एव कथं विद्यते तात्पर्यविषय अन्वयबोधः तादृश तात्पर्यविषय इत्युक्ते तात्पर्यार्थ विषयक तात्पर्यविषय अन्वयबोधः तादृश अन्वयबोधविशिष्टा विद्यते सा आकाङ्क्षा उपहिता किं कारणम् इत्युक्ते तस्य तं बोधं प्रति सा एव कारणम् इति कृत्वा इदानीं प्रथम यद्यपि माता विद्यते तत्र सीमन्त इति संस्कारः तत्र प्रथमगर्भस्य एव क्रियते द्वितीयगर्भस्य तावत् द्वितीयगर्भं प्रत्यपि सा एव किल जननी तर्हि पुनः पुनः क्रियताम् इत्युक्ते अथवा एवम् अस्तु तदपि क्षेत्रस्य संस्कारः वा सः संस्कारः बीजस्य वा इत्येवं विचारः अस्ति अथवा विवाहः जातः प्रथमं तावत् कश्चन शिशुः जातः इति कृत्वा द्वितीयशिशुः यदा जायते पुनः अपि विवाहः कर्तव्यः इति वदति वा तथा नास्ति किल तर्हि तद्वत् प्रथमक्षणे या आकाङ्क्षा विद्यते सा आकाङ्क्षा प्रयोजिका भवति किं प्रति प्रयोजिका इत्युक्ते शाब्दबोधं प्रति प्रयोजिका भवति परन्तु यदि सा एव आकाङ्क्षा अन्वयबोध किं तात्पर्यविषय अन्वयबोध उपहिता भवति तर्हि सा शाब्दबोधं प्रति कारणं शाब्दबोधं न जनयति इति तात्पर्यं यदि सा एव अनुपहिता इत्युक्ते इदानीं प्रथमक्षणे सा कथं विद्यते इत्युक्ते तात्पर्यविषय अन्वयबोध अनुपहिता विद्यते तृतीयक्षणे तावत् सा कथं विद्यते द्वितीयक्षणजात शाब्दबोध प्रयुक्त तात्पर्यविषय अन्वयबोध उपहिता विद्यते इति कारणात् सा तृतीयक्षणे पुनः अपि शाब्दबोधं तृतीयादिषु क्षणेषु नोत्पादयति पुरुजिदा उपहितत्वात् अनुपहितत्वाभावात् इदं सुल्लिको जातबोधस्थले अवगतं जातबोधस्थले अजनितान्वयबोधत्वरूपस्य तात्पर्यविषयान्वयबोधानुविधत्वस्य अभावेन उक्तदोष अनवकाशात् अदेदा विषयं जातबोधस्थले इत्युक्ते द्वितीयक्षणापेक्षया किं बोधः जातः तर्हि तृतीयक्षणं स्वीकुरु तृतीयक्षणमेव कथं विद्यते जातबोधस्थलं विद्यते तत्र अजनित अन्वयबोधत्वरूपस्य तात्पर्यविषयान्वयबोध अनुपहितत्वस्य तात्पर्यविषयान्वयबोधानुपहितत्वं नाम किम् इति पृष्टे अजनित अन्वयबोधत्वरूपत्वम् अवगतं वा அப்ப இதுக்கு முன்னாடி போதத்தை உண்டாக்காம இருந்தார்னா அவர் புது போதத்தை உண்டு பண்ணுவார் இதே ஆகாங்ஷா இதுக்கு முன்னாடி போதத்தை உண்டு பண்ணிட்டார்னு சொன்னால் இவர் காரணமாக இருந்தாலும் கூட காரணத்துவம் இது காரணம் மாதிரி தெரிஞ்சாலும் கூட அந்த காரணத்தோட ஒரு அம்சம் இல்லை அது ஆகாங்ஷா தत्र ஆகாங்ஷாத்வம் வித்யते परन्तु तात्पर्य विषय अन्वयबोध अनुपहितत्वं नास्ति एवञ्च कस्याः आकाङ्क्षायाः कारणत्वम् इति पृष्टे सर्वस्याः अपि आकाङ्क्षायाः न कारणत्वम् अपि तु तात्पर्य
விஷயான்வயபோத அனுபகிதத்வாவச்சின்ன ஆகாங்ஷாயாக ஏவ காரணத்துவம் அப்படின்னு வச்சுக்கோ. போதுமா? அந்த அதுக்கு என்னன்னா அஜனித அன்வய போதத்துவம் அப்படின்னு சொல்கிறார். ஜனிதான்வய போதத்துவம், அஜனித அன்வய போதத்துவம். ஏன அன்வய போதः ஜனிதः சஹ ஜனிதான்வய போதः. ஏன அன்வய போதः, அன்வய போதான்னு ஏன் சொன்னார்னா பிரகிருத்தியே ஏகः அர்த்தः பிரத்யயாத் ஏகः அர்த்தः உபயோः மத்தியே யः அன்வயः தாதிருஷ அன்வய போதம் பிரத்யேவ ஆகாங்ஷா காரணம் பவதி. சாப்தபோதம் நீ சொன்னீங்க. சாப்தபோதம்னா புதுசாக ஒன்று வரப்போகிறதில்ல. இவா ரெண்டு பேருக்கு ஒரு கனெக்டிவிட்டி இது ஏற்படுத்துறது இல்லையா? அதான் என்ன பண்ணால் அன்வய போதன்ற வார்த்தையை போட்டார். அந்த அன்வய போதம் என்ன இருக்குது? தாத்பரிய விஷயமாகிறது. எதனுடைய தாத்பரியம்? இந்த ஆகாங்ஷாவுடைய தாத்பரியம். ஏன்னா உண்டாகாத வரைக்கும் என்ன தாத்பரியம்? பிரகிருத்தியர்த்தமும் பிரத்யார்த்தமும் ஏதோ கண்ணா பண்ணால் எந்த வகையில் வேணால் அன்வயிச்சா போதும்னு இஷ்டம் இல்லை. நான் எதிர்பார்க்குற இந்த கிரமத்தில் அதுதான் தாத்பரிய விஷயம். கஹ இत्युक्ते प्रकृते घटम् इत्यत्र घटपदार्थ घट इति प्रकृत्यर्थस्य अम् इति प्रत्ययार्थस्य च केनापि प्रकारेण सम्बन्धः इति नास्ति, परन्तु निष्ठत्वरूपसम्बन्धः स्यात्. अवगतं वा? तद् स एव सम्बन्धः तात्पर्यविषयः. एवं च तात्पर्यविषयः यः अन्वयबोधः इत्यः अन्वयः. कः अन्वयः? निष्ठत्वम् इति अन्वयः. स एव सम्बन्धः. तादृश अन्वयबोधः, तादृश अन्वयबोध उपहितत्वम्. उपहितत्वं नाम किं? तत्र जनकत्वेन रूपेण उपहितत्वम् अथवा तज्जन्यत्वेन रूपेण अयम् अस्ति. कः? बोधः. तादृशबोधं प्रति यदि कारणत्वं विद्यते तर्हि उपहितत्वं विद्यते. तस्य नूतनशाब्दबोधं प्रति कारणत्वं न इति अर्थम्. जातबोधस्थले अजनितान्वयबोधत्वरूपस्य तात्पर्यविषयान्वयबोधानुभेदत्वस्याभावेन उक्तदोषानवकाशात् यदि तु अनेन वाक्येन अनन्तरं भवतु. श्रीगुरुभ्यो नमः.